श्रीकुलदेवीस्तोत्रम् ॐ नमस्ते श्रीशिवाय कुलाराध्याकुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वां कुलाम्बाकुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहिमां शरणागतः त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहिमां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां कुलगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वद्वत्सलोहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना कुलदेवी कुलदेवीस्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहिमां शिवगेहिनी ॐ नमस्ते श्रीशिवाय कुलेश्वरी, कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहिमां शरणागतः त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहिमां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां कुलगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वद्वत्सलोहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना कुलेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहिमां शिवगेहिनी ॐ नमस्ते श्रीशिवाय कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वां कुलाम्बाकुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहिमां शरणागतः त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहिमां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां कुलगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वद्वत्सलोहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना कुलेश्वरी कुलदेवीस्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहिमां शिवगेहिनी ॐ नमस्ते श्रीशिवाय कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वाम् कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहिमाम् शरणागतः त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहिमां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां कुलगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्सलोहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्नाकुलेश्वरी कुलदेवीस्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी ॐ नमस्ते श्रीशिवाय कुलाराध्या कुलेश्वरी कुलसंरक्षिणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वां कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि कुलस्वामिनी विश्ववन्द्यां महाघोरां त्राहिमां शरणागतः त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहिमां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां कुलगौरवां त्वदीये कुले जातः त्वामेव शरणं गतः त्वद्वत्सलोहम् आद्ये त्वं रक्ष पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः कुलदेवी स्तोत्रमिदम् सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी इति श्रीकुलदेवीस्तोत्रं सम्पूर्णम्